श्रीगणेशाय नमः। नारद उवाच प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्ष गजवक्त्रं चतुर्थमं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशैतो गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्द्र न च विघ्नभयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्या धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थिं लभते गतिं। जपेत् गणपतिस्तोत्रं षड्मासे फलं लभेत् ब्रह्मचर्यसिद्धिं च लभते न संशयः। अष्टेभ्यो ब्राह्मणेभ्यः स्वलिखित्वा समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। इति श्रीनारदपुराणे संकटनाशन गणपतिस्तोत्रम् श्रीगजाननचरणार्पणमस्तु। ओं गं गणपतये नमो नमः।